अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णा सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे
ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती। अन्नपूर्णे सदा पूर्णे
शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे
शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वती अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णा सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धिदं
भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्धितं भिक्षां देहि च पार्वते।